अथ श्री विष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः। केशवः पातु पादौ मे जङ्घे नारायणोऽवतु। माधवो मे कटिं पातु गोविन्दो गुह्यमेव च। नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः। उरु त्रिविक्रमः पातु हृदयं पातु मे नरः। श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम। पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु। एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः। निर्भयो जायते भूत वेतालग्रहराक्षसात्। पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः। पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः। ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलधृग्विष्णुः पद्मकिञ्जल्कल्मसन्निभः। आग्नेयामरविन्दाक्षो मुसली मधुसूदनः। त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः। वायव्यां माधवो वज्री तरुणादित्यसन्निभः। ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः। विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः। अधश्च पद्मनाभो मे सहस्रांशु समप्रभः। सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः। इन्द्रगोपप्रभः पायात् पाशहस्तो पराजितः। स बाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः। एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः। एवं रक्षाविधायाथ दुर्धर्षो जायते नरः। सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। अथ श्री गरुडकवचम्। श्रीगणेशाय नमः। अस्य श्री गरुडकवचस्तोत्रमन्त्रस्य नारद ऋषिः, वैनतेयो देवता, अनुष्टुप्छन्दः। मम श्री वैनतेय प्रीत्यर्थे जपे विनियोगः। शिरो मे गरुडः पातु ललाटं विनतासुतः। नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः। नासिकां पातु सर्पारिः वदनं विष्णुवाहनः। सूर्यसुतानुजः कण्ठं भुजौ पातु महाबलः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। नखान्नखायुधः पातु कच्छो मुक्तिफलप्रदः। स्तनौ मे विहगः पातु हृदयं पातु सर्पः। नाभिं पातु महातेजः कटिं पातु सुधाहरः। उरु पातु महावीरः जानुनी चण्डविक्रमः। जङ्घे दण्डायुधः पातु गुल्फो विष्णुरथः सदा। सुपर्णः पातु मे पादौ तार्क्ष्यपादाङ्गुली तथा। रोमकूपानि मे वीरो त्वचं पातु भयापहा। इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं। यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति। त्रिसन्ध्यं यः पठेन्नित्यं बन्धनात् मुच्यते नरः। द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात्। एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। वज्रपञ्जरनामेदं कवचं बन्धनमोचनम्। इति श्री नारदगरुणसंवादे श्रीगरुडकवचम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युताय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे। लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे। यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगाय मलात्मने। सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने। नमः कालाय कलये कामितार्थप्रदाय च। नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने। सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने। पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते। आग्रेसराय तुलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने। वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने। धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे। गुह्याय गुह्यपतये गुरवे गुणधारिणे। कारुण्याय शरण्याय कान्तायामृतमूर्तये। केशवाय नमस्तेस्तु नमो दामोदराय च। सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने। भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने। नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णो पाहि मां करुणाकर। चंद्र स्तोत्र। श्वेतांबरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः। चन्दोऽमृतात्मा वरदः शशाकः श्रेयांसेमहं प्रददातु देवः। दधिशकतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणः पोषयन्त्योषधीवनं सर्वानरसहेतुतुं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायता सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः। अथ श्री आदित्यहृदयस्तोत्रम्। श्रीगणेशाय नमः। ॐ अस्य आदित्यहृदयस्तोत्रागस्त्य ऋषिः अनुष्टुप्छन्दः। आदित्यहृदयभूतो भगवान् ब्रह्मा देवता निरस्ताशेषविघ्नतया ब्रह्मा विद्यासिद्धौ सर्वत्र जयसिद्धौ च विनियोगः। अथ स्तोत्र। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं दैवतश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद्राम अगस्त्यो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यम् अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्हीनः प्रजाप्राण ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वसहस्रार्चिर्सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डो सुबान्। हिरण्यगर्भशिशिरस्तपनो हस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः। धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिर्ये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते। ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोऽभिनिर्घ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वै भूतं तमेष सृजति प्रभुः। पायत्येष तपस्त्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। देवाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः। एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् त्रावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्ता ततो गत्यो जगाम स यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघव प्रयतात्मवान्। आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतं। सर्वयत्नेन महता वृतस्तस्त्ववधेद्भवत्। अथ रविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रभृष्यमाणः निशिचरपतिं सक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। अथ श्री विष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः। केशवः पातु पादौ मे जङ्घे नारायणोऽवतु। माधवो मे कटिं पातु गोविन्दो गुह्यमेव च। नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः। उरु त्रिविक्रमः पातु हृदयं पातु मे नरः। श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम। पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु। एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः। निर्भयो जायते भूत वेतालग्रहराक्षसात्। पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः। पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः। ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलधृग्विष्णुः पद्मकिञ्जल्कल्मसन्निभः। आग्नेयामरविन्दाक्षो मुसले मधुसूदनः। त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः। वायव्यां माधवो वज्रे तरुणादित्यसन्निभः। ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः। विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः। अधश्च पद्मनाभो मे सहस्रांशु समप्रभः। सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः। इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः। स बाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः। एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः। एवं रक्षाविधायाथ दुर्धर्षो जायते नरः। सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। अथ श्री गरुडकवचम्। श्रीगणेशाय नमः। अस्य श्री गरुडकवचस्तोत्रमन्त्रस्य नारद ऋषिः, वैनतेयो देवता, अनुष्टुप्छन्दः। मम श्री वैनतेय प्रीत्यर्थे जपे विनियोगः। शिरो मे गरुडः पातु ललाटं विनतासुतः। नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः। नासिकां पातु सर्पारिः वदनं विष्णुवाहनः। सूर्यसुतानुजः कण्ठं भुजौ पातु महाबलः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। नखान्नखायुधः पातु कच्छो मुक्तिफलप्रदः। स्तनौ मे विहगः पातु हृदयं पातु सर्पः। नाभिं पातु महातेजः कटिं पातु सुधाहरः। उरु पातु महावीरः जानुनी चण्डविक्रमः। जङ्घे दण्डायुधः पातु गुल्फो विष्णुरथः सदा। सुपर्णः पातु मे पादौ तार्क्ष्यपादाङ्गुली तथा। रोमकूपानि मे वीरो त्वचं पातु भयापहा। इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति। त्रिसन्ध्यं यः पठेन्नित्यं बन्धनात् मुच्यते नरः। द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात्। एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। वज्रपञ्जरनामेदं कवचं बन्धनमोचनम्। इति श्री नारदगरुणसंवादे श्रीगरुडकवचम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युतायाव्ययाय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे। लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे। यज्ञाय यज्ञपतये माधवाय मुरारये। जलस्थाय स्थलस्थाय सर्वगाय मलात्मने। सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने। नमः कालाय कलये कामितार्थप्रदाय च। नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने। सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने। पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते। आग्रेसराय तुलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने। वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने। धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे। गुह्याय गुह्यपतये गुरवे गुणधारिणे। कारुण्याय शरण्याय कान्तायामृतमूर्तये। केशवाय नमस्तेस्तु नमो दामोदराय च। सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने। भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने। नानाभेदविभेदाय नानारूपधराय च। नमस्ते भगवान् विष्णो। पाहि मां करुणाकर। चंद्र स्तोत्र। श्वेतांबरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्दोऽमृतात्मा वरदः शशाकः श्रेयांसेमहं प्रददातु देवः। दधीशकतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणः पोषयन्त्रोषधीवनं सर्वानरसहेतुतुं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायता सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः। अथ श्री आदित्यहृदयस्तोत्रम्। श्रीगणेशाय नमः। ॐ अस्य आदित्यहृदयस्तोत्रागस्त्यऋषिः अनुष्टुपछन्दः। आदित्यहृदयभूतो भगवान् ब्रह्मा देवता निरस्ताशेषविघ्नतया ब्रह्मा विद्यासिद्धौ सर्वत्र जयसिद्धौ च विनियोगः। अथ स्तोत्र। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतश्च समागम्य द्रष्टुमभ्यागतोरणम् उपगम्याब्रवीद्राम अगस्त्यो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यम् अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्हीनः प्रजाप्राण ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वसहस्रार्चिर्सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डो सुबान्। हिरण्यगर्भशिशिरस्तपनो हस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः। धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणामधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिर्ये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारङ्गाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते। ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामी कराभाय हरये विश्वकर्मणे नमस्तमोभिनिर्घ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वै भूतं तमेष सृजति प्रभुः पायत्येष तपस्त्येष वर्षत्येष गभस्थिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां देवाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः। एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् त्रावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्ता ततो गत्स्यो जगाम स यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा धारयामास सुप्रीतो राघव प्रयतात्मवान्। आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतं। सर्वयत्नेन महता वृतस्तस्त्ववधेद्भवत्। अथ रविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रभृष्यमाणः। निशिचरपतिं सक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। अथ श्री विष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः। केशवः पातु पादौ मे जङ्घे नारायणोऽवतु। माधवो मे कटिं पातु गोविन्दो गुह्यमेव च। नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः। उरु त्रिविक्रमः पातु हृदयं पातु मे नरः। श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम। पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु। एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः। निर्भयो जायते भूत वेतालग्रहराक्षसात्। पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः। पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः। ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलधृग्विष्णुः पद्मकिञ्जल्कल्मसन्निभः। आग्नेयामरविन्दाक्षो मुसली मधुसूदनः। त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः। वायव्यां माधवो वज्रे तरुणादित्यसन्निभः। ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः। विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः। अधश्च पद्मनाभो मे सहस्रांशु समप्रभः। सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः। इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः। स बाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः। एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः। एवं रक्षाविधायाथ दुर्धर्षो जायते नरः। सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। अथ श्री गरुडकवचम्। श्रीगणेशाय नमः। अस्य श्री गरुडकवचस्तोत्रमन्त्रस्य नारद ऋषिः, वैनतेयो देवता, अनुष्टुप्छन्दः। मम श्रीवैनतेय प्रीत्यर्थे जपे विनियोगः। शिरो मे गरुडः पातु ललाटं विनतासुतः। नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः। नासिकां पातु सर्पारिः वदनं विष्णुवाहनः। सूर्यसुतानुजः कण्ठं भुजौ पातु महाबलः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। नखान्नखायुधः पातु कच्छो मुक्तिफलप्रदः। स्तनौ मे विहगः पातु हृदयं पातु सर्पः। नाभिं पातु महातेजः कटिं पातु सुधाहरः। उरु पातु महावीरः जानुनी चण्डविक्रमः। जङ्घे दण्डायुधः पातु गुल्फो विष्णुरथः सदा। सुपर्णः पातु मे पादौ तार्क्ष्यपादाङ्गुली तथा। रोमकूपानि मे वीरो त्वचं पातु भयापहा। इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं। यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति। त्रिसन्ध्यं यः पठेन्नित्यं बन्धनात् मुच्यते नरः। द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात्। एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। वज्रपञ्जरनामेदं कवचं बन्धमोचनम्। इति श्री नारदगरुडसंवादे श्रीगरुडकवचम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल। नमस्ते करुणाराशे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युतायाव्ययाय च। कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे। लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे। यज्ञाय यज्ञपतये माधवाय मुरारये। जलस्थाय स्थलस्थाय सर्वगाय मलात्मने। सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने। नमः कालाय कलये कामितार्थप्रदाय च। नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने। सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने। पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते। आग्रेसराय तुलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे गुह्याय गुह्यपतये गुरवे गुणधारिणे। कारुण्याय शरण्याय कान्तायामृतमूर्तये केशवाय नमस्तेस्तु नमो दामोदराय च। सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने। नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णु पाहि मां करुणाकर। चंद्र स्तोत्र। श्वेतांबरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः चन्दोऽमृतात्मा वरदः शशाकः श्रेयांसेमहं प्रददातु देवः। दधीशकतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणः पोषयन्त्योषधीवनं सर्वानरसहेतुतुं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायता सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः। अथ श्री आदित्यहृदयस्तोत्रम्। श्रीगणेशाय नमः। ॐ अस्य आदित्यहृदयस्तोत्रागस्त्यऋषिः अनुष्टुपछन्दः। आदित्यहृदयभूतो भगवान् ब्रह्मा देवता निरस्ताशेषविघ्नतया ब्रह्मा विद्यासिद्धौ सर्वत्र जयसिद्धौ च विनियोगः। अथ स्तोत्र। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतश्च समागम्य द्रष्टुमभ्यागतोरणम् उपगम्याब्रवीद्राम अगस्त्यो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यम् अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनं आयुर्वर्धनमुत्तमं। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्हीनः प्रजाप्राण ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वसहस्रार्चिर्सप्तसप्तिर्मरीचिमान्। तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डो सुबान्। हिरण्यगर्भशिशिरस्तपनो हस्करो रविः। अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः। धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिर्ये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते। ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे। भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने। कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे। नमस्तमोऽभिनिर्घ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वै भूतं तमेष सृजति प्रभुः। पायत्येष तपस्त्येष वर्षत्येष गभस्थिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। देवाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः। एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन् त्रावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्ता ततो गत्स्यो जगाम स यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघव प्रयतात्मवान्। आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतं। सर्वयत्नेन महता वृतस्तस्त्ववधेद्भवत्। अथ रविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रभृष्यमाणः। निशिचरपतिं सक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। अथ श्री विष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः। केशवः पातु पादौ मे जङ्घे नारायणोऽवतु। माधवो मे कटिं पातु गोविन्दो गुह्यमेव च। नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः। उरु त्रिविक्रमः पातु हृदयं पातु मे नरः। श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम। पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु। एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः। निर्भयो जायते भूत वेतालग्रहराक्षसात्। पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः। पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः। ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलधृग्विष्णुः पद्मकिञ्जल्कल्मसन्निभः। आग्नेयामरविन्दाक्षो मुसली मधुसूदनः। त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः। वायव्यां माधवो वज्रे तरुणादित्यसन्निभः। ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः। विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः। अधश्च पद्मनाभो मे सहस्रांशु समप्रभः। सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः। इन्द्रगोपप्रभः पायात् पाशहस्तो पराजितः। स बाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः। एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः। एवं रक्षाविधायाथ दुर्धर्षो जायते नरः। सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। अथ श्री गरुडकवचम्। श्रीगणेशाय नमः। अस्य श्री गरुडकवचस्तोत्रमन्त्रस्य नारद ऋषिः, वैनतेयो देवता, अनुष्टुप्छन्दः। मम श्री वैनतेय प्रीत्यर्थे जपे विनियोगः। शिरो मे गरुडः पातु ललाटं विनतासुतः। नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः। नासिकां पातु सर्पारिः वदनं विष्णुवाहनः। सूर्यसुतानुजः कण्ठं भुजौ पातु महाबलः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। नखान्नखायुधः पातु कच्छौ मुक्तिफलप्रदः। स्तनौ मे विहगः पातु हृदयं पातु सर्पः। नाभिं पातु महातेजः कटिं पातु सुधाहरः। उरु पातु महावीरः जानुनी चण्डविक्रमः। जङ्घे दण्डायुधः पातु गुल्फो विष्णुरथः सदा। सुपर्णः पातु मे पादौ तार्क्ष्यपादाङ्गुली तथा। रोमकूपानि मे वीरो त्वचं पातु भयापहा। इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं। यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति। त्रिसन्ध्यं यः पठेन्नित्यं बन्धनात् मुच्यते नरः। द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात्। एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। वज्रपञ्जरनामेदं कवचं बन्धमोचनम्। इति श्री नारदगरुडसंवादे श्रीगरुडकवचम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल। नमस्ते करुणाराशे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युतायाव्ययाय च। कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे। लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे। यज्ञाय यज्ञपतये माधवाय मुरारये। जलस्थाय स्थलस्थाय सर्वगाय मलात्मने। सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने। नमः कालाय कलये कामितार्थप्रदाय च। नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने। सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने। पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते। आग्रेसराय तुलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने। वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने। धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे। गुह्याय गुह्यपतये गुरवे गुणधारिणे। कारुण्याय शरण्याय कान्तायामृतमूर्तये। केशवाय नमस्तेस्तु नमो दामोदराय च। सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने। भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने। नानाभेदविभेदाय नानारूपधराय च। नमस्ते भगवान् विष्णो पाहि मां करुणाकर। चंद्र स्तोत्र। श्वेतांबरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः। चन्दोऽमृतात्मा वरदः शशाकः श्रेयांसेमहं प्रददातु देवः। दधीशकतुषाराभं क्षीरोदार्णवसम्भवं। नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः। हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणः पोषयन्त्योषधीवनं। सर्वानरसहेतुतुं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं। ध्यायता सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः। अथ श्री आदित्यहृदयस्तोत्रम्। श्रीगणेशाय नमः। ॐ अस्य आदित्यहृदयस्तोत्रागस्त्यऋषिः अनुष्टुपछन्दः। आदित्यहृदयभूतो भगवान् ब्रह्मा देवता। निरस्ताशेषविघ्नतया ब्रह्मा विद्यासिद्धौ सर्वत्र जयसिद्धौ च विनियोगः। अथ स्तोत्र। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं। रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतश्च समागम्य द्रष्टुमभ्यागतो रणम्। उपगम्याब्रवीद्राम अगस्त्यो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनं। येन सर्वा नरिन्वत्स। समरे विजयिष्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यम् अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्हीनः प्रजाप्राण ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वसहस्रार्चिर्सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डो सुबान्। हिरण्यगर्भशिशिरस्तपनो हस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः। धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिर्ये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते। ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोऽभिनिर्घ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वै भूतं तमेष सृजति प्रभुः। पायत्येष तपस्त्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। देवाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः। एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन् त्रावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्ता ततो गत्स्यो जगाम स यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघव प्रयतात्मवान्। आदित्यं प्रेक्ष्य जपत्वेदं। परं हर्षमवाप्तवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतं। सर्वयत्नेन महता वृतस्तस्त्ववधेद्भवत्। अथ रविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रभृष्यमाणः। निशिचरपतिं सक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। अथ श्री विष्णुरक्षास्तोत्रम्। अथवा केशवाद्यस्तु रक्षां कुर्यात् प्रयत्नतः। केशवः पातु पादौ मे जङ्घे नारायणोऽवतु। माधवो मे कटिं पातु गोविन्दो गुह्यमेव च। नाभिं विष्णुश्च मे पातु जठरं मधुसूदनः। उरु त्रिविक्रमः पातु हृदयं पातु मे नरः। श्रीधरः पातु कण्ठं च ऋषिकेशो मुखं मम। पद्मनाभः स्तनौ पातु शीर्षं दामोदरोऽवतु। एवं विन्यस्य चाङ्गेषु जपकाले तु साधकः। निर्भयो जायते भूत वेतालग्रहराक्षसात्। पुनर्न्यसेत् प्रयत्नेन ध्यानं कुर्वन् समाहितः। पुरस्तात् केशवः पातु चक्रे जाम्बूनदप्रभः। पश्चान्नारायणः शङ्खे नीलजीमुतसन्निभः। ऊर्ध्वन्मिन्दीवरश्यामो माधवस्तु गदाधरः। गोविन्दो दक्षिणे पार्श्वे धन्वी चन्द्रप्रभो महान्। उत्तरे हलधृग्विष्णुः पद्मकिञ्जल्कल्मसन्निभः। आग्नेयामरविन्दाक्षो मुसले मधुसूदनः। त्रिविक्रमः खड्गपाणिर्नैऋत्यां ज्वलनप्रभः। वायव्यां माधवो वज्रे तरुणादित्यसन्निभः। ऐशान्यां पुण्डरीकाक्षः श्रीधरः पट्टिसायुधः। विद्युत्प्रभो हृषीकेश ऊर्ध्वे पातु समुन्दरः। अधश्च पद्मनाभो मे सहस्रांशु समप्रभः। सर्वायुधः सर्वशक्तिः सर्वाद्यः सर्वतोमुखः। इन्द्रगोपप्रभः पायात् पाशहस्तोपराजितः। स बाह्याभ्यन्तरे देहमव्याद्दामोदरो हरिः। एवं सर्वत्र निश्चिन्द्रं नाम द्वादशपञ्जरं। प्रविष्टोऽहं न मे किञ्चित् द्वयमस्ति कदाचनः। एवं रक्षाविधायाथ दुर्धर्षो जायते नरः। सर्वेषु नृहरिर्मन्त्र वर्गेष्वेवं विधिर्मतः। अथ श्री गरुडकवचम्। श्रीगणेशाय नमः। अस्य श्री गरुडकवचस्तोत्रमन्त्रस्य नारद ऋषिः, वैनतेयो देवता, अनुष्टुप्छन्दः। मम श्री वैनतेय प्रीत्यर्थे जपे विनियोगः। शिरो मे गरुडः पातु ललाटं विनतासुतः। नेत्रे तु सर्पः पातु कर्णौ पातु सुरार्चितः। नासिकां पातु सर्पारिः वदनं विष्णुवाहनः। सूर्यसुतानुजः कण्ठं भुजौ पातु महाबलः। हस्तौ खगेश्वरः पातु कराग्रे तरुणाकृतिः। नखान्नखायुधः पातु कच्छो मुक्तिफलप्रदः। स्तनौ मे विहगः पातु हृदयं पातु सर्पः। नाभिं पातु महातेजः कटिं पातु सुधाहरः। उरु पातु महावीरः जानुनी चण्डविक्रमः। जङ्घे दण्डायुधः पातु गुल्फो विष्णुरथः सदा। सुपर्णः पातु मे पादौ। तार्क्ष्यपादाङ्गुली तथा रोमकूपानि मे वीरो त्वचं पातु भयापहा। इत्येवं कवचं दिव्यं पापघ्नं सर्वकामदं यः पठेत् प्रातरुत्थाय विषदोषं प्रणश्यति। त्रिसन्ध्यं यः पठेन्नित्यं बन्धनात् मुच्यते नरः। द्वादशाहं पठेद्यस्तु मुच्यते शत्रुबन्धनात्। एकवारं पठेद्यस्तु मुच्यते सर्वकिल्बिषैः। वज्रपञ्जरनामेदं कवचं बन्धनमोचनम्। इति श्री नारद गरुण संवादे श्री गरुण कवचम्। अथ श्री विष्णुस्तुतिः। नमस्ते देवदेवेश नमस्ते भक्तवत्सल नमस्ते करुणाराशे नमस्ते नन्दविक्रम। गोविन्दाय सुरेशाय अच्युताय च कृष्णाय वासुदेवाय सर्वाध्यक्षाय साक्षिणे। लोकस्थाय हृदिस्थाय अक्षरायात्मने नमः। अनन्तायादिबीजाय आद्यायाखिलरूपिणे। यज्ञाय यज्ञपतये माधवाय मुरारये जलस्थाय स्थलस्थाय सर्वगाय मलात्मने। सच्चिद्रूपाय सौम्याय नमः सर्वार्घनाशिने। नमः कालाय कलये कामितार्थप्रदाय च। नमो दान्ताय शान्ताय विष्णवे जिष्णवे नमः। विश्वेशाय विशालाय वेधसे विश्ववासिने। सुराध्यक्षाय सिद्धाय श्रीधराय नमो नमः। ऋषिकेशाय धैर्याय नमस्ते मोक्षदायिने। पुरुषोत्तमाय पुण्याय पद्मनाभाय भास्वते। आग्रेसराय तुलाय आग्रेसरायात्मने नमः। जनार्दनाय जैत्राय जितामित्राय जीविने। वेदवेद्याय विश्वाय नारसिंहाय ते नमः। ज्ञानाय ज्ञानरूपाय ज्ञानदायाखिलात्मने। धुरन्धराय धुर्याय धराधाराय ते नमः। नारायणाय सर्वाय राक्षसानीकवैरिणे। गुह्याय गुह्यपतये गुरवे गुणधारिणे। कारुण्याय शरण्याय कान्तायामृतमूर्तये। केशवाय नमस्तेस्तु नमो दामोदराय च। सङ्कर्षणाय सर्वाय नमस्त्रैलोक्यपालिने। भक्तप्रियाय हर्ये नमः सर्वार्तिनाशिने। नानाभेदविभेदाय नानारूपधराय च नमस्ते भगवान् विष्णु पाहि मां करुणाकर। चंद्र स्तोत्र। श्वेतांबरः श्वेतवपुः किरीटी श्वेतधुतिर्दण्डधरो द्विबाहुः। चन्दोऽमृतात्मा वरदः शशाकः श्रेयांसेमहं प्रददातु देवः। दधिशकतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं। क्षीरसिन्धुसमुत्पन्नो रोहिणीसहितः प्रभुः हरस्य मुकुटावास बालचन्द्र नमोऽस्तु ते। सुधामया यत्किरणः पोषयन्त्रोषधीवनं। सर्वानरसहेतुतुं नमामि सिन्धुनन्दनं। राकेशं तारकेशं च रोहिणीप्रियसुन्दरं ध्यायता सर्वदोषघ्नं नमामिन्दुं मुहुर्मुहुः। अथ श्री आदित्यहृदयस्तोत्रम्। श्रीगणेशाय नमः। ॐ अस्य आदित्यहृदयस्तोत्रागस्त्यऋषिः अनुष्टुपछन्दः। आदित्यहृदयभूतो भगवान् ब्रह्मा देवता निरस्ताशेषविघ्नतया ब्रह्मा विद्यासिद्धौ सर्वत्र जयसिद्धौ च विनियोगः। अथ स्तोत्र। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितं रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितं। दैवतश्च समागम्य द्रष्टुमभ्यागतो रणम् उपगम्याब्रवीद्राम अगस्त्यो भगवांस्तदा। राम राम महाबाहो शृणु गुह्यं सनातनं येन सर्वा नरीन् वत्स समरे विजयिष्यसे। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपन्नित्यम् अक्षयं परमं शिवं। सर्वमङ्गलमाङ्गल्ये सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं। सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवः स्कन्दः प्रजापतिः महेन्द्रो धनदः कालो यमः सोमो ह्यपां पतिः। पितरो वसवः साध्या अश्विनो मरुतो मनुः वायुर्हीनः प्रजाप्राण ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुर्हिरण्यरेता दिवाकरः। हरिदस्वसहस्रार्चिर्सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भोस्त्वष्टा मार्तण्डो सुबान्। हिरण्यगर्भशिशिरस्तपनो हस्करो रविः अग्निगर्भोदिते पुत्रः शङ्खं शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्यजुःसामपारगः। धनवृष्टिरपां मित्रो विन्ध्यवीथिप्लवङ्गमः। आतपी मण्डली मृत्युः पिङ्गलः सर्वतापनः। कविर्विश्वो महातेजः रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणामधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिर्ये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हर्यस्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमः उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमोऽस्तु ते। ब्रह्मेशानाच्युतेशाय सुरायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोभिनिर्घ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वै भूतं तमेष सृजति प्रभुः। पायत्येष तपस्त्येष वर्षत्येष गभस्थिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। देवाश्च क्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमं प्रभुः। एनमापत्सु कृच्छेषु कान्तारेषु भयेषु च। कीर्तयन् पुरुषः कश्चिन् त्रावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं जहिष्यसि। एवमुक्ता ततो गत्स्यो जगाम स यथागतम्। एतच्छ्रुत्वा महातेजा नष्टशोको भवत्तदा। धारयामास सुप्रीतो राघव प्रयतात्मवान्। आदित्यं प्रेक्ष्य जपत्वेदं परं हर्षमवाप्तवान्। तिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागतं। सर्वयत्नेन महता वृतस्तस्त्ववधेद्भवत्। अथ रविरवदनिरीक्ष्य रामं मुदितमनः परमं प्रभस्यमाणः। निशिचरपतिं सक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति।